अथ सप्तदशं दशकम् उत्तानपादनृपतेर्मनुनन्दनस्य जाया बभूव सुरुचिर्नितरामभीष्टा अन्या सुनीतिरिति भर्तुरनादृता सा त्वामेव नित्यमगतिः अङ्के पितुः सुरुचिपुत्रकमुत्तमं तं दृष्ट्वा ध्रुवः किल सुनीतिसुतोऽधिरोक्ष्यन् आ चिक्षिपे किल शिशुः सुतरां सुरुच्य दुःसन्त्यज खलु भवद्विमुखैरसूय त्वन्मोहिते पितरि पश्यति दारवश्ये दूरं दुरुक्तिनिहतः स गतो निजाम्बा सापि स्वकर्मगतिसन्तरणाय पुंसां त्वत्पादमेव शरणं शिशवेशंस आकर्ण्यसोऽपि भवदर्चननिश्चितात्मा मानी निरेत्य नगरात् किल पञ्चवर्षः सन्दृष्ट तपसा मधुकाननान्ते ताते हृदये नगरीं गतेन श्रीनारदेन परिसान्त्वितचित्तवृत्तं क्रमवर्धितेन निन्ये कठोरतपस किलपजमासान् तावत्तपो बलनिरुच्छ्वसिते दिगन्ते करुणार्द्रचेताः त्वद्रूपचिद्रसनिलीनमतेः पुरस्तादाविर्बभूविथ विभो गरुडाधिरूढः दर्शनप्रमदभारतरङ्गितन्तं दृग्भ्यां निमग्नमिवरूपरसायनेते तुष्टूषमाणमवगम्यकपोलदेशे संस्पृष्टवानसि दरेण तथा दरेण तावद्विबोधविमलं प्रणुवन्तमेनं माभाषथास्त्वमवगम्य तदीयभावम् राज्यं चिरं समनुभूय भजस्व भूयः सर्वोत्तरं ध्रुवपदं विनिवृत्तिहीनम् इत्युचिषि त्वयि गते नृपनन्दनोऽसौ आनन्दिताखिलजनो नगरीमुपेतः रेमे चिरं भवदनुग्रहपूर्णकामः ताते गते च वनमादृतराज्यभारः यक्षेण देवनिहते पुनरुत्तमेऽस्मिन् यक्षै स युद्धनिरतो विरतो मनुक्त्या शान्त्या प्रसन्नहृदया धनदादुपेता त्वद्भक्तिमेव सुदृढामवृणोन्महात्मा अन्ते भवत्पुरुषनीतविमानयातो मात्रा समं ध्रुवपदेमुदितो यमस्ते एवं स्वभृत्यजनपालनलोलधीस्त्वं वातालयाधिपनिरुन्धि ममामयौघान श्रीहरगे नमः